व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः अद्य यतो हि साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य व्याख्यानं चलति। अद्य स्नान्नलोपः अनिदितां हल उपधायः किङ्गिति शास इदं हलोः इत्येतेषां सूत्राणां व्याख्यानं जायमानं विद्यते। त्रादौ स्नान्नलोपः इति सूत्रविषये काशिकाकारः कथयति स्नात् इति स्नम् अयम् उत्सृष्ट अकारः गृह्यते। अत्र स्नात् इत्यनेन यः स्नम् प्रत्ययः रुदादिभ्यः स्नम् इति सूत्रेण विहितः यः स्नम् प्रत्ययः तत्र उत्सृष्टमकारः अत्र मकारस्य लोपं विधाय यः अवशिष्यते स्नो इति तस्य ग्रहणम् अत्र भवति। ततः उत्तरस्य नकारस्य लोपः भवति स्नम् इति। तेन अनक्ति भनक्ति हिनस्ति एवं भूतानि उदाहरणानि एतस्य दत्तानि सन्ति। अर्थात् अत्र स्नम् इत्यत्र केवलं नकारः अवशिष्यते शकारस्यापि संज्ञा भवति मकारस्यापि संज्ञा भवति इत्यर्थः। अतएव अत्र उक्तमस्ति स्नान्नलोपः इत्यत्र स्नम् इत्येव उत्सृष्ट अकारः अत्र गृह्यते। ततः अर्थात् अकार उत्तरस्य अकारः गृह्यते विसृष्ट मकारः गृह्यते ततः उत्तरस्य नकारस्य लोपः भवति। तेन नकारस्य लोपे कृते अत्र अनक्ति भनक्ति हिनस्ति इति रूपं सिद्ध्यति। अत्र एतद्विषये अत्र विचारणीयमस्ति। उच्यते तावत् अत्र किमस्ति स्नम् इति यद् वर्तते तत् मित् प्रत्ययः मित् प्रत्ययत्वात् अयं प्रत्ययः अन्त्यादचः परः भवति न तु धातोः परः भवति। तेन यथा अंज धातुः वर्तते अंज धातोः यदा लट् लकारः तिप् प्रत्ययः एवं भंज धातुः हिंस धातुः एतेभ्यः धातुभ्यः यदा लट् लकारः भवति लट् लकारस्य स्थाने तिप् प्रत्ययः भवति अंजति भंजति हिंसति इत्यवस्था जायते।
तत्र रुधादिगणे एतेषां धातूनां पाठात् रुदादिभ्यः श्नम् इति सूत्रेण श्नम् प्रत्ययः भवति मित्वात् सः प्रत्ययः अंज इति अकारस्य अनन्तरं भंज इति भकार घटकस्य अकारस्य अनन्तरं हिंस इत्यत्र हि घटकस्य इकारस्य अनन्तरं श्नम् प्रत्ययः भवति। तत्र शकारस्य मकारस्य संज्ञा लोपे कृते न इति अवशिष्यते। तेन अ न ज इति भ न ज इति हि न स इति अवस्था भवति। अत्र धातुघटकः यः नकारः भंज इत्यत्र यं रूपः अंज इत्यत्रापि यं रूपः वर्तते हिंस इत्यत्रापि अनुस्वार रूपः नकारः वर्तते। तस्य अनेन स्नानलोपः इति सूत्रेण लोपः भवति। तेन अनज भनज हिनस् इति भवति। जकारस्य कुत्ते चरते अनक्ति भनक्ति हिनस्ति इति एवं रूपेण जायते। एवं एतस्य सूत्रस्य अत्र आवश्यकता वर्तते। अत्र श्न इति यद् ग्रहणं कृतं वर्तते स्नानलोपः इत्यत्र तत्रैव आशंका वर्तते शकारवतः ग्रहणं किम् शकारवतस्य क्षम्यतां शकारवतः नकारस्य ग्रहणं किमर्थम् इत्यर्थः प्रश्नः। तदा उच्यते यत्र केवलं न प्रत्ययः वर्तते तत्रापि तथा न स्यात्। एतदर्थम् अत्र वर्तते यथा यज्ञानां यत्नानाम् अत्र किं जायते अत्र नङ् प्रत्यय यज धातोः यत् धातोः अत्र नङ् प्रत्ययः वर्तते। अत्र शकारवान् नकारः नास्ति अतः अत्र न भवति। तेन अत्र किं स्यात् यत्न इत्यत्र अत्रापि दीर्घस्य तत्र क्षम्यताम् अत्र न इति परे अत्र यत्न यज्ञ इत्यत्र सुपि च इति परत्वात् कृतेपि दीर्घत्वस्तन्भावात् अत्र लोपः स्यात्। एतदर्थम् अत्र श्न इति कृतं वर्तते। एवं विष्णानां प्रश्नानाम् अत्रापि तथैव उक्तं वर्तते। विष्णानां प्रश्नानाम् इत्यत्र कथं न भवति तदा उच्यते विष्ण इत्यत्र यः श्न स लाक्षणिकः वर्तते न प्रतिपदोक्तः। श्नम् इत्यत्र श्न इति प्रतिपदोक्तः वर्तते। तत्र एका परिभाषा भवति लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणम्। अतः प्रतिपदोक्तस्य श्नः इत्यस्यैव ग्रहणं भवति। विष्णः प्रश्न इत्यत्र यः श्नः यः वर्तते सा लाक्षणिकः नङ् प्रत्यये कृते तादृशं स्वरूपं तस्य भवति इति कृत्वा तस्य ग्रहणम् अत्र न क्रियते इत्येवं प्रतिपादितं काशिका ग्रन्थे। अधुना पश्यामः वयम् अत्र भाष्यग्रन्थं भाष्यकारः इत्यत्र अस्मिन् विषये किं वदति। भाष्यकारः अत्र शङ्कते अथ किमर्थं श्नमः शकारस्य ग्रहणं क्रियते न नान्नलोपः इत्येव उच्यते। नान्नलोपः इत्येव कथं नोच्यते इति प्रश्नः। उच्यते नान्नलोपः इति यत्युच्यमाने नन्दिता नन्दकः इत्यत्र प्रसज्येते। नदी समृद्धौ इत्यत्र नन्दधातुः इति भवति। नदी धातुः तत्र वर्तते तत्र नन्द इति रूपं जायते अत्रापि स्यात्। एवं तर्हि वक्ष्यामि नान्नलोपो अनिदिताम् एवं तर्हि कथयेत् अनिदितां तत्र नान्नलोपः नान्नलोपः अनिदिताम् अनिदितः ये धातवः सन्ति अनिदितः तत् विषये तस्य प्रयोगः न भवति। हलु उदाय किङिति अनिदिताम् इति अनिदिताम् इति इत्यस्य अत्र अनुवृत्तिः स्यात्। उच्यते नैवं शक्यम् इह न स्यात् हिनस्ति अत्र न स्यात् हिस् हिंसायाम् इति धातुः अनिदित अत्र वर्तते एवं धातुः तस्मात् नैवं शक्यम् अतः एवं न भवितुमर्हति। न चेदेवं नन्दिता नन्दकः इत्यत्र प्रसज्येत् तर्हि एवं तर्हि किङिति इति वर्तते।
किङित् इति वर्तते अनेन किं भवति तर्हि किङित् इति वर्तते किङित् प्रत्यये परे भवति तर्हि हिनस्ति इत्यत्रापि न स्यात् तर्हि किं करणीयम् उच्यते नैषा परसप्तमी अत्र परसप्तमी नास्ति का तर्हि सत् सप्तमी किङित् इत्यत्र सति सप्तमी वर्तते न तु परसप्तमी वर्तते किङिति परे नहीं एवं नास्ति किङिति सति इत्येवं तात्पर्यं किङिति सति इति सत् सप्तमी उच्यते यदा एवं उच्यते तर्हि एवमपि नन्दमानः इत्यत्र प्राप्नोति अत्र शानच् इति प्रत्ययः नन्दमान शानच् प्रत्ययः अत्र षित्वात् सर्वधातुकः तत्र अपि सार्वधातुकः ङिद्वत् भवति इति कृत्वा अत्र ङिति परे अत्र नन्दमानः अत्र प्राप्तः स्यात् तदा उच्यते एवं तर्हि न शब्द एव अत्र ङित्वेन विशेष्यते ङिच्चेन् न शब्दः भवेत् भवति यदा अत्र श्नम् इत्यत्र यः न वर्तते संज्ञित् भवति श्नम् प्रत्ययः षित्वात् सार्वधातुक संज्ञकः अपित्वात् ङिच् च भवति अतः यः किङित् न वर्तते तत्रैव अत्र स्यात् यत्नानां यज्ञानाम् इत्यत्र तथा नास्ति तो एवमपि यज्ञानां यत्नानाम् इत्यत्र प्राप्नोति अत्र तु प्राप्तः स्यात् कथमिति यतो हि यत्र नङ् प्रत्ययः वर्तते नङ् प्रत्ययः ङित् वर्तते यत्न इत्यत्र यज्ञ इत्यत्र तर्हि यत्र प्राप्तः स्यात् उच्यते दीर्घत्वम् अत्र बाधकं भविष्यति अत्र दीर्घः एतस्य बाधकः स्यात् अतः अत्र न भवितुमर्हति प्रश्नः भवति इदं हि सम्प्रदार्यं दीर्घत्वं क्रियतां न लोपः इति किं करणीयम् अत्र न लोपः वा करणीयः अथ च दीर्घो वा करणीयः यतो हि यज्ञ नाम यत्न नाम अत्र यज्ञ घटकायः नकारः यत्न घटकायः लकारः संज्ञित वर्तते प्रत्ययोपि वर्तते तस्मात् परः यः नाम घटकः नकारः नुट् नुडागम रूपः तस्य स्नान्न लोपः इति सूत्रेण लोपः स्यात् तत्र लोपस्य प्राप्तिः वर्तते अथ च सुच तत्र एवं नाम इति सूत्रेण दीर्घस्य प्राप्तिः वर्तते अत्र किं करणीयम् यदि अति प्रश्नः भवति इदं हि सम्प्रदायं दीर्घत्वं क्रियतां न लोपः इति किमत्र कर्तव्यम् उच्यते परत्वात् न लोपः परत्वात् तत्र न लोपस्य प्राप्तिः स्यात् तेन यत्नानां यज्ञानाम् इत्यस्य रूपस्य सिद्धिः न भवितुमर्हेत् तस्मात् शकार ग्रहणं कर्तव्यम् अतएव शकार ग्रहणम् अत्र क्रियते अत्र परत्वात् कथम् उक्तम् यतो हि अत्र निरवकाशत्वात् नाम इति दीर्घः एव अपवादत्वात् बाधित्वा भविष्यति तदा उच्यते एवं न नाम इति दीर्घः यः वर्तते नाम इति सूत्रेण यः दीर्घः विधीयते सद्भानूनाम् अग्नीनाम् इत्यत्र चरितार्थः तत्र स्नानलोप इत्यस्य प्राप्तिरेव नास्ति तत्र चरितार्थः वर्तते एवं स्नानलोपः इति सूत्रमपि अनक्ति भनक्ति इत्यत्र चरितार्थः अत्र तु परत्वात् न लोपस्यैव अत्र स्थितिः स्यात् इति कृत्वा अत्र परत्वात् न लोपः इत्युक्तं न तु अनवकाशात्वात् इत्युक्तं वर्तते एवं अग्रे तावत् उच्यते अथ क्रियमाणेऽपि शकार ग्रहणे इह कस्मान्न भवति विष्णानां प्रश्नानां तस्य उत्तरमपि तथैव लक्षण प्रतिपदोक्तस्य ग्रहणमिति कृत्वा अत्र न प्रवर्तते अत्र लाक्षणिकं भवति विष्णु प्रश्न इत्यत्र अश्ना इति अतएव अत्र न दोषः तो एवं रूपेण एतस्य सूत्रस्य विषये अत्र प्रतिपादनं विहितं भगवता भाष्यकारेण
अत्र कश्चन विचारः कैयटनागेशाभ्यामपि विहितः, तत्र वयं किञ्चित् विचारयामः। अत्र यः विचारः अत्र भाष्ये आगतः किङ्गिति इति विषये। किङ्गिति इत्यत्र सति सप्तमी वा वर्तते, परसप्तमी वा वर्तते। अत्र पूर्वं सत सप्तमी इति आदाय अत्र विचारः सञ्जातः यत् अत्र किङ्गिति इत्यत्र इति वर्तते एवं हिनस् इत्यत्र न प्राप्नोति, तदा उच्यते नैषा परसप्तमी तर्हि सत्सप्तमी किङ्गिति। एतद्विषये अत्र कैयटः कथयति श्नमेव ङिदस्ति इति हिनस्ति इत्यादौ न लोपः सिद्धः। कथं पुनः संभवत्यां परसप्तम्यां सतसप्तमी शक्या विज्ञातुं यथेष्टं वाक्यशेषाध्याहारात् अदोषः। ङिति सति इत्येव हि विज्ञायमाने पौर्वापर्यानाश्रयणात् नास्ति तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्या परिभाषायाः उपस्थानम्। यदा तु औपश्लेषिकेऽधिकरणे सप्तमी तदा किं पूर्वस्य कार्यम् अथ परस्य इति अनिव प्रसंगे नियमाय अत्र परिभाषोपस्थानं भवति इत्येव रूपेण अत्र प्रतिपादितं वर्तते। एवमेव अत्र यत् उक्तम् अत्र यथेष्टम् इति, यथेष्टं वाक्यशेषाध्याहारात् अदोषः इति कैयटेन उक्तम्। अत्र यथेष्टम् इति प्रतीकमेव आदाय अत्र नागेशः व्याख्याति। कथयति सः तस्मिन्निति इति परिभाषायां निर्दिष्टे इत्यस्य कारक विभक्त्यधिकरण सप्तम्यन्तत्वेन अधिकरण सप्तम्यन्ते एव प्रवृत्तेः इति कथनस्य आशयः। उपपद विभक्तेः इति न्यायेन अधिकरण सप्तम्येव तत्र उचिता स्पष्टं चेदं पंचमे कैयटे। अतएव कर्तिकर्मणोः कृति इति सूत्रे निर्दिश्यमानस्य क्षमतां तत्र तस्मिन् दृष्टि परिभाषा इति परिभाषा न प्रवर्तते। कृति इति सप्तसप्तमीत्वा कृति सति प्रत्यासत्या तत्प्रगत्यर्थ कर्तिकर्मणो षष्ठी इति तस्य अर्थः जायते। इको एणच इत्यादौ तु उपश्लिष्टस्य इत्यध्याहृत्य अचि उपश्लिष्टस्य इकः इति अन्वयेन अत्र दोषः न भवति। संहिताम् इति सूत्रे भाष्ये इति भाष्यकारेण तत्र स्थापितम्। एतेन सप्तम्यामपि किं पूर्वा सत्ता उत परा इति संदेहः भवत्येव परिभाषायाः प्रवृत्तौ अनियम प्राप्ति स्यात् इति कृत्वा अत्र अयं यथेष्टम् इति अर्थात् लक्ष्यानुसारी यद् व्याख्यानम् उचितं तदेव व्याख्यानम् आदरणीयम् इति यथेष्टम् इत्यस्य आशयः इत्येव आशयं प्रकटितवान् अत्र नागेशः। अग्रे तावत् सूत्रं वर्तते अनिदितां हल उपधायाः किङ्गिति। एतत् सूत्रविषये अत्र काशिकाकारः वदति यत् अनिदिताम् अङ्गानां हलन्तानाम् उपधायाः नकारस्य लोपः भवति किङ्गिति परतः। अर्थात् एवं भूतः हलन्त धातुः यः अनिदित भवति, अर्थात तत्र इकार इति संज्ञकः नास्ति, तथा भूतस्य धातोः यः नकारः उपधाभूतः तस्य लोपः भवति अनेन सूत्रेण। यथा ध्वंस धातुः स्रंस धातुः अत्र नकारस्य लोपः भवति। कथं भूते प्रत्यय परे किङ्गिति प्रत्यय परे। तो यतैव इत्र अत्र उच्यते अनिदिताम् अङ्गानां हलन्तानाम् उपधायाः नकारस्य लोपः भवति किङ्गिति प्रत्यय परतः। यथा ध्वंस धातुः स्रंस धातुः वर्तते। अत्र ध्वंस धातुः यदक्ता प्रत्ययः, स्रंस धातुः यदक्ता प्रत्ययः, ध्वंसता स्रंसता इति भवति।
अत्र किंचित् प्रत्ययः त प्रत्ययः ताव् इति वर्तते। तस्य परे अत्र अनित् धातु भवति स्रंस धातु ध्वंस धातु तद्घटकः नकारः उपधाभूतः न तस्य लोपः अनेन सूत्रेण क्रियते। तेन स्रस्तः ध्वस्तः स्रस्यते ध्वस्यते सुनि स्रस्यते दनि ध्वस्यते इत्येव रूपेण एते प्रयोगः दर्शितः। सनि स्रस्यते दनि ध्वस्यते अत्र स्रंस ध्वंस धातोः अत्र यङन्तस्य प्रयोगः वर्तते। यङ् अत्र ङित् भवति तस्मिन् परे अत्र अनेन सूत्रेण नकारस्य लोपः भवति। अनिदितामिति किं? नन्द्यते नानन्द्यते नन्दते इति रूपं वर्ते कर्मणि लकारे अत्र यक् प्रत्ययः कित् भवति नानन्द्यते इत्यत्र यङ् प्रत्ययः वर्तते यङन्तः अयं प्रयोगः। अतः अत्रापि स्यात् अनिताम् इत्युक्ते केवलम् अङ्गानां हलन्तानाम् उदयः नकारस्य लोपः भवति तर्हि अत्रापि लोपः प्रसज्येत न भवेत् इति कृत्वा अनिताम् इत्युक्तं वर्तते। अत्र नदि धातुः इदित् वर्तते अतः अत्र निषेधः न प्रवर्तते तत्र लोपः न प्रवर्तते। हल इति किं? हलन्तानाम् इत्युक्तं वर्तते। तो नीयते ने नीयते अत्र तु नकारः वर्तते उभधायामेव वर्तते किन्तु अयं धातु हलन्तः नास्ति अजन्तः वर्तते इति अत्र न प्रवर्तते। उपधाय इति किं? नह्यते न नह्यते अत्र नः धातु नः बन्धने इति धातुः वर्तते। तत्र यद्यपि नकारः वर्तते उभधाभूतः न तत्र उभधाभूतस्तु नास्ति किन्तु अतएव अत्र प्रश्नः उभधायः इति किम्? अत्र उभधाभूतः नकारः नास्ति केवलं नकारः वर्तते धातुघटकः। उभधा इति न स्यात् उभधा इति कथनं न भवेत् तर्हि अत्रापि प्राप्नुयात्। अत्र नकार लोपे कृते अह्यते आह्यते इत्येव रूपं सिद्धं स्यात् न तु नह्यते न नह्यते इति कृत्वा अत्र उभधायः इति कथनं जायते। किङित् इति किं? स्रंसिता ध्वंसिता अत्र त्रिच् प्रत्ययः वर्तते। अयं त्रिच् प्रत्ययः किङित् नास्ति। अत्र किङिति कथनं न भवेत् चेत् तर्हि अत्रापि नकार लोपे कृते स्रसिता ध्वसिता इति रूपं स्यात् न तु स्रंसिता ध्वंसिता इति। अनिदितां न लोपे लङ्गिकम्प्यो उपताप शरीर विकारयोः उपसंख्यानं कर्तव्यम्। लघि धातु कप्पि धातु लङ्घि धातु कप्पि धातु अत्र उपताप शरीर विकार उपताप इत्यर्थे शरीर विकार इत्यर्थे अत्र किं भवति? नकार लोपः भवति तेन विगलितः विकपितः इति भवति। उपताप शरीर विकारयोः इति किं? विलङ्घितः विकम्पितः अत्र न भवति। एवं रञ्जेरणौ मृगरमण उपसंख्यानं कर्तव्यम्। रञ्ज धातोः अपि मृगरमण विषये अत्र नकारस्य लोपः करणीयः। रजयति अन्यथा रञ्जयति भवति। जानी ज्रीश क्वनु क्वक्नसु रञ्जो मन्ताश्च मित्वात् उपधा ह्रस्वत्वम्। जनि धातु जुष धातु कनासु धातु रञ्ज धातु अमन्ताश्च अमन्ता है अमन्ताश्च अत्र किं भवति? उपधाय ह्रस्वत्वं भवति। एवं अत्र यथा रञ्जयति वस्त्राणि तो अत्र रञ्जयति वस्त्राणि मृगरमणे इति किं? रञ्जयति वस्त्राणि अत्र जनि ज्रीस् क्नासु रञ्जो मन्ताश्च इति मित्वात् अर्थात एवं मित् विधायकं धातुः वर्तते। मित् विधायकं तत्र वाक्यं वर्तते। एवं भूताः धातवः मित् भवन्ति। तो अत्र रञ्ज धातुः अपि मित् वर्तते न रञ्ज रजयति तो राजयति इति न जायते अर्थात दीर्घः न भवति। घिनोणि च रञ्जेर् उपसंख्यानं कर्तव्यम्। घिनोणि च घिनोणि प्रत्यये परे रञ्ज धातोः अपि बुब्धाभूतस्य नकारस्य लोपः भवति तेन रागी इति जायते। त्यज रज भज इति निपातनात् वा सिद्धम् अथवा त्यज रज इति निपातनात् अपि तत्सिद्धं भवतु अर्हति। तो एवं अग्रे त्रैप उच्यते
राजा का राजा न राजा सूपसंख्यानम एतेषां शब्दानां नकार लोपस्य उपसंख्यानं करणीयं। यथा रजि धातु रजकः इति भवति, रजन रंजन इति भवति, रजः इति भवति। अत्र सर्वत्र नकारस्य लोपः भवति अनेन वार्तिकेन। तो इत्थम् एतस्य विषये सूत्रस्य विषये काशिकाकारेण अत्र भूयान् विचारः विहितः। तद्विषयक एव विचारः अत्र भाष्येऽपि समागतः। वस्तुतः भाष्य विचारस्यैव संक्षेपेण उल्लेखः काशिकाकारेण विहितः। भाष्यकारः तत्र सम्यक्तया तथैव विवेचनं विदधाति। अनितां न लोपे लङ्गि कम्प्यो रूपताप शरीर विकारयोः रूप संख्यानं कर्तव्यम्। अर्थात् अनितां धातूनां न लोपे तत्र लङ्गि धातु कम्पि धातु एनयोः अपि धातवोः यः नकारः तस्य लोपः भवति। कदा भवति? उपताप विषये शरीर विकार विषये। यथा विगलितः अत्र विपूर्वक लङ्गि धातोः अत्र नकारस्य लोपे कृते विलगितः इति भवति। एवं कंप धातोः अपि विकपितः इति भवति। तत्र शरीर विकार विषये उपताप विषये विगलितः, शरीर विकार विषये विकपितः। उपताप शरीर विकारयोः किमर्थम्? अर्थात् तत्र न चेत् भवेत् तर्हि विलङ्गितः विकम्पितः इति रूपं भवति। विगलितः अत्र विपूर्वक लघि धातोः अत्र गत्यर्थः कर्तरिक्तः प्रत्ययः। अत्र कथं भूतः? अत्र उपतापः कृच्छ प्राप्तिः अत्र उपतापः गृह्यते। रोग रूपः उपतापः अत्र न गृह्यते। कथं? यथा द्वन्द्वोपताप गृह्यात् इति। अन्यथा शरीर विकार ग्रहणम् अत्र केवलं कुर्यात्। अतः विकम्पितः इत्यत्रापि गत्यार्थः कर्मक इति गत्यार्थत्वात् कर्तरि उक्तः प्रत्ययः अत्र वर्तते। शरीर विकारः अत्र व्याधिः उच्यते न तो स्थौल्यादि। कंपेः अतद् विषयत्वात् एवं प्रतिपादितं कैयटेनापि। अग्रे तावत् वार्तिकं भवति वृंघे रच्च निठि। वृंघे रचि रच्चनिट् उपसंख्यानं कर्तव्यम्। निबरहकः वृंघ धातोः अचि परे अनिटि अचि परे किं भवति? उपधा लोपः भवति। उपधा घटकस्य नकारस्य लोपः भवति। तेन निबरहकः भवति, अन्यथा निवृंहकः इति रूपं स्यात्। अचि इति किम्? अचि प्रत्यये उपसंख्यानं करणीयम्। अचि अनिठि प्रत्यये उच्यते निवृंह्यते। अत्र यक् प्रत्ययः वर्तते, अत्र न भवति। एवं अनीति इति किम्? अनिटि इति किमर्थं? निवृंहितः अत्र इडागमः वर्तते। निवृंह्यतु इत्रापि इडागमः तर्हि भवति। अत्र प्रश्नः भवति तर्हि वृंघे रच्चनिटि इत्यस्य उपसंख्यानं करणीयं, तत्तर्हि उपसंख्यानं कर्तव्यं वा न कर्तव्यं? व्रीहिः प्रकृत्यन्तरम्। अतः व्रीहि इति अन्या प्रकृतिः वर्तते। कथं विज्ञायते? अचि इति लोप उच्यते, अनजादौ अपि दृश्यते, निवृह्यते इत्यपि। अचि इति लोपः कुछ उच्यते, अनजादौ अपि दृश्यते, निवृह्यते इति रूपं भवति। अत्र यक् प्रत्यय अनिटि इत्युच्यते, इडादौ अपि दृश्यते, निवर्हिता निवर्हितुम् अत्र विंघ धातोः अत्र त्रिच प्रत्ययः तुमुन् प्रत्ययः इडागमोऽपि तत्र विहितः वर्तते, तथापि भवति। अजादौ अपि न दृश्यते, निवृंहयति निवृंहकः निवृंहयते त्रणिच् प्रत्ययः निवृंहकः अत्र डौर् प्रत्ययः, अत्रापि न भवति। नकारस्य लोपः उदाभूतस्य नकारस्य लोपः, तत्र किमर्थम्? तदा उच्यते व्रीहि व्रीहि वृद्धौ इति पाठात्। तो एवं एतद् विषये अत्र उच्यते यत्र यत्र तथा भूतस्य धातोः प्रयोगः दृश्यते तेन रूपेण तत्र निर्णयः क्रियते। अतएव अत्र
किंचित अन्यत् करणीयं भवति। अतएव भाष्यकारः करे तत्रैव संख्यानं कर्तव्यं न कर्तव्यं व्रीहिः प्रकृत्यन्तरम्, अर्थात भिन्नः सः धातुः वृह धातुः तेषाम् अत्र निवृह्यते निवर्हितुम् एते प्रयोगाः वर्तन्ते। यः वृङ्घ धातुः वर्तते सः अन्यः, अतः अत्र उपसंख्यानस्य आवश्यकता नास्ति। रञ्जेरणौ मृगरमणे रञ्ज धातुः अपि अत्र नकारस्य लोपः भवति यदा मृगरमण इत्यर्थः भवति तस्य धातुः। रञ्जेर मृगरमणौ संख्यानो राजयत् मृगान्। मृगरमणे इति किमर्थं? रञ्जयति वस्त्राणि, अत्र वस्त्राणां तत्र रङ्गदान विषये तत्र प्रयोगः वर्तते। मृगरमणे नास्ति इति कृत्वा अत्र नकारस्य लोपः न भवति। घिनोणि च घिनोणि चोपसंख्यानं कर्तव्यं। घिनोड़ प्रत्यय परेपि उदाभूतस्य नकारस्य लोपः भवति। तेन उच्यते एवं अत्र घिनोणि विषये उच्यते घिनोणि निपातनात् सिद्धम्। घिनोणि विषयेपि नकारस्य लोपस्य उपसंख्यानं करणीयम् इति वार्तिककारः कथयति। भाष्यकारः कथयति घिनोणि निपातनात् सिद्धं भवति, निपातनादेव तत्र लोपः स्यात्, तत्र नकार लोपार्थम् अत्र पृथक्तया वचनं न करणीयम् इत्यर्थः। घिनोणि निपातनात् सिद्धं किनिपातनं त्यज रजेति, त्यज रज इति निपातनं वर्तते। अशक्यं धातु निर्देशे निपातनं तंत्रम आश्रयितुम्, अर्थात धातु निर्देशे निपातनं तंत्रम आश्रयितुम् अशक्यम् अर्थात न कर्तुं शक्यते। इह दोषः स्यात् दशनः करणे दंष्ट्र, अत्र दोषः स्यात् अत्र नकारस्य लोपः न भवति, दंष्ट्र इति तादृशः एव अत्र लोपः वर्तते। तदा उच्यते नैतद्धातु निपातनम्। दशनः करणे दंष्ट्र अत्र धातु निपातनम् अस्ति। किं तर्हि प्रत्ययान्तस्य एतद् रूपम्, अत्र प्रत्ययान्तस्य रूपं भवति। कथं? तस्मिंश्च प्रत्यये लोपः भवति। दंश संज स्वपाम शपि इति सूत्रं वर्तते। तेन अत्र दंश धातोः अत्र शपि परे तस्य लोपः भवति, तेन तत्र कार्यं भवति, अर्थात् शबन्तस्य रूपं भवति। अत्र कैयटः प्रतिपादयति यत् यङ् लुङ् निवृत्त्यर्थश्च तत्र शप निर्देशः घिनोणि तु ताच्छील्ये विधीयते रूढिशब्द प्रकाराश्च ताच्छीलकाः इति कृत्वा तच्छीले एवं एतस्य विषये उपसंख्यानं कृतम्। अग्रे तावत् पुनः वार्तिकं भवति। रज कर जन रजः सूपसंख्या, रज धातोः कर धातोः जन धातोः रज कर जन रजः उपसंख्यानं करणीयम्। रजकः रजनं रज इति, रौल् प्रत्ययः रजकः इति, ल्युट् प्रत्ययः रजनम् इति, एवमेव अच् प्रत्ययः रजः इति। तो रज कर जन रजः सुकित्वात् सिद्धम्, अर्थात एतेषां सिद्धि कित्वात् भवति। कथं? किते एव इते औणादिकाः। अत्र उणादि प्रत्ययेन कित् उणादि प्रत्ययेनैव एतेषां सिद्धिः अत्र भवति। तेन अत्र नकारस्य लोपः भवति कित्वात् अनितां किति परे, अनितां हलुदा किङ्गिति सूत्रेण लोपः भवति। यथा रुचकः भुवनं शिरः एतेषां सिद्धिः भवति। यथा अत्र रुचकः इत्यत्र, अत्र रजक इत्यत्र कुनु प्रत्ययः, अत्र कुनु शिल्पि संज्ञयोः इति कुनु प्रत्ययः, रजकी इति संयोगादाख्यम् इति ङी प्रत्ययः, अपुं प्रयोगे तु अत्र ङीष् प्रत्ययः न भवति इति भाष्यकारस्य कथनं वर्तते। रजनम् इति रञ्जेः क्युन् प्रत्ययः वर्तते, तेन रजनम् इति भवति। अत्र बाहुल्कात् अत्र टित् भवति सः, तेन रजनीति अत्र ङीष् अपि सिद्ध्यति। रज इत्यत्र भूरञ्जिभ्यां कित् इति असुन् प्रत्ययः, तेन भूवः रजः
अत्र भुवस् इति शब्दः भवति, रजस् इति शब्दः भवति, रजः धूलिः इत्यत्र, अत्र असुन् प्रत्ययः कित् असुन् प्रत्ययः भवति। अतः एते स्वयमेव सिद्धाः भवन्ति, अत्र एतस्य सूत्रस्य आवश्यकता नास्ति तथा विधानाय इति कथनस्य आशयः अत्र वर्तते। तो एवं एतेषां सूत्राणाम् अत्र विचारः अत्र सञ्जातः। शास इदं हलोः इति सूत्रविषयेपि अत्र काशिकाकारदृष्ट्या यादृशः विचारः तदुच्यते, भाष्यदृष्ट्या या विचारः तद्विषये वयम् आगामिनि दिने कथयामः। अत्र कथयामः केवलं तावत् काशिकादृष्ट्या। काशिकाकारः कथयति शास धातोः उपधायाः इकारादेशः भवति अंगि परतः हलादौ च कितिङिति परतः अन्वशिषत् इत्यत्र इकारादेशे कृते एवं भवति, अन्वशिषताम् अन्वशिषन्। हलादौ किं शिष्टः शिष्टवान्, अत्र अंगि परतः हलादौ च कितिङिति, शिष्टः शिष्टवान् अत्र किति परे भवति, तत्तवतु प्रत्यय ङिति प्रत्यय आवां शिष्वः, अत्र अंग प्रत्ययः वयं शिष्मः, शिष्वः शिष्मः, अत्र ङिति प्रत्ययः वस्मस् इत्यत्र। ईत्वे कृते शासिवसि घसिनां इति षत्वं भवति। अंगहलो इति किमर्थं, शासति शशासतु शशासुः, अत्र न तु अंग परे वर्तते न तु हल परे वर्तते, अतः न भवति। क्वौ च शासः इत्थं भवति इति वक्तव्यं। किप् प्रत्यये परे शास धातुः इत्थं भवति। आर्यान् शास्तीति आर्यशीः, अत्र किप् प्रत्ययः मित्रशी इत्यत्राभ्यथै वर्तते, तेन अत्र शास इत्थं कृते सति मित्रशीः आर्यशीः इति सिद्ध्यति। यस्मात् शास धातोः अंग विहितः शास अनुशिष्टो इत्यस्मात् तस्यैव इदं ग्रहणम् इष्यते। आंगः शासु इच्छायाम् इत्यस्य ग्रहणं न भवति। आशास्ते आशास्यमानः, अर्थात् शास अनुशिष्टो इति धातोः एव ग्रहणं भवति शास इति शब्देन। किप् प्रत्यये तु तस्यापि भवति, किप् प्रत्यय विषये तस्यापि ग्रहणं भवति। आशीः आशौ आशीषः, क्षियाशीः प्रैषेषु तिङ्गाकाङ्क्षम् इति निपातनाद्वा एतेषां सिद्धि भवितुमर्हति। तो एवं काशिका ग्रन्थेपि एतस्य विषये विचारः सञ्जातः। अद्य अत्र विरम्यते। एतद्विषये वयं तावत् आगामिनि दिने विचारं कुर्मः। अद्य अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।